अभिवृद्धि अर्थे सिद्धि अर्थे पूजितो सुरासुरे सर्वविघ्न विनाशाय श्रीमन्महागणाधिपतये नमः। ओम अयारम्भ कर्माय शुभाय शुभं भवतु। अध्यारम्भ कर्माय शुभं शुभं भवतु। अयारम्भ कर्माय मंगल भगवान विष्णु मंगल नूतन मंगल पुंडरीकाक्ष मंगल गरुड़ध्वज माधव माधव वास्तु माधव माधव हरि स्मृति सदा नित्यो सकल कार्ये। ओम वरुणाय नमः। वरुणाय नमः पत्रांग वरुणाय वासं नमः। वरुणाय उपादासं नमः। गन्धकरतकटकं स्वामी वरुणबन्धोर्नमः। पुष्पाणि कोशं धूपस्वादिपुष्पपाद्य पुष्पाणि कोशं विघ्नहन्तः निवारणस्तोत्रणी विघ्नाटवी हव्यवा विघ्नव्यालकुलो विमानो विघ्नेशो पञ्चानन विघ्नतुङ्गगिरिः प्रभेदनपवि विघ्नाविले पारवे विघ्न भगवानः प्रचण्ड पवन विघ्नेशो पातुनं। ओम पंचदेवता नमः। पादासन नमः। गन्धो नमः। पुष्पाणि कोशं धूपस्वादिपुष्पपाद्य पुष्पं पुष्पाणि बहुसर आयुर्देयस्व देहि श्रियं देहि त्वमेव च पुत्र पौत्र प्रपाचहि देहि मे गणनायक। गणपत्यादि पंचदेवताभ्यो दुर्भावदेवतं पुष्पं पुष्पाणि बहुसर। ओम दुर्गा छिन्नमस्ता सोमसिद्धभुवना मंगला हिंगलाकी अपराध भुवना कामरूपी कराळे। ओम रामदेवतेभ्यो नमः। रामदेवाय आसन नमः। पादासन नमः। गन्धोर नमः। पुष्पाणि कोशं पुष्पाणि कोशं स्थानेश्वरी नमस्তুभ्यं सौख्यप्रदायिनी स्थानिकामप्रदे देवी सदा मंगलकारिणी। रामदेवतं कृपापदं पुष्पं पुष्पाणि कोशं दुर्गे दुर्गविनाशिनी भवभयोरा भक्तमनोहारिणी कामाक्षी महाभगवती वागीश्वरी दुर्गिनी वन्दे सुन्दरी भैरवी सुचरिता सिद्धेश्वरी रेणुका पराई वरदायिनी गिरिसुता कुर्वन्तु सुभाजले। ओम रामदेवतेभ्यो ध्यान पुष्पं समर्पयामि। ओम धनुर्वश्याः दिव्यश्री पूर्णकुम्भादिजरूपगणिका पुष्पमाला पताका सत्यं वश्यं तं वादजिनजतकाञ्चनं शुक्लधान्या मुक्ता माणिक्यराजा सुखपीकनकुला कुर्वन्तु ते मङ्गलम्। ओम इन्द्रादितस्तु गोपाय नमः। मावाय वक्त्राङ्गसः आसन नमः। पादासन नमः। गन्धोर नमः। पुष्पाणि कोशं पुष्पाणि पुष्पाणि बहुसर। ओम श्रीमतो मंगल विष्णु चंद्रभास्कर वरुणं धर्मादि कालगुणं विष्णु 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 गंगेश गंगेश धाम एतानि पुत्रो बाबुना तो भरला मनोज नागसूत्रेषु उत्पन्नः मनोज कुमार दास तस्यः श्रीः प्रणपूजा मातृपूजा होम कल्प्यते नानादि ग्रह भुवनार्थे मनोविष्ट फलप्राप्त्यर्थे सपरिवाराविष्ट खण्डनार्थे शापदोषो तापदोषो अपूर्वय चौरभय नानादि ग्रह भुवनार्थे वरुण पूजा मातृपूजा वस्त्रधारा होम कल्प्यते संकल्पकाय भक्तनो विष्णुर् विष्णुर् विष्णु शुक्लां वरदं विष्णुं शशिवर्णं ध्याये सर्वविघ्नवसने शुभसंकल्पं भातरुद्रगायकी पुरुषोत्तमनित्यं गोविंद पुंडरीकाक्ष रक्षमां शरणं नमः। विष्णु विष्णु अद्य प्रदेशे चैत्रमासे शुक्लपक्षे नवमायायामितुः पंडितवासरे यथा क्षेत्रे वृषराशि श्रीभास्करे मिथुन राशि श्रीभास्करे चंद्रमस्ति भौम आदि ग्रह विष्णु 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 नागसूत्रस्य मनोजकुमारदासस्य नानादिग्रहपनार्थे सपरिवार विष्टखण्डनार्थे धर्मपूजा मात्र होम संकल्प। अश्वनी संकल्प सिद्धिरस्तु ଯାହା ତୁମେ ଶିବ ସଂକଳ୍ପ ମସ୍ତ ଶୁଭମ। ତାକୁ ଏଥର ଗୋଟେ ରେଜା ପକେଇବି।